श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 12 सर्गः। रावणादीनां विवाहः। राक्षसेन्द्रोऽभिषिक्तस्तु भ्रातृभ्यां सहितस्तदा ततः प्रदानं राक्षस्याः भगिन्याः समचिन्तयत्। स्वसारं कालकेयाय दानवेन्द्राय राक्षसीं ददौ शूर्पणखां नाम विद्युज्जिह्वाय नामतः। अथ दत्त्वा स्वयं रक्षः मृगयाम् अटते स्म तत्रापश्यत्ततो राम मयं नामदितेः सुतम्। कन्यासहायं तं दृष्ट्वा दशग्रीवो निशाचरः अपृच्छत् को भवानेकः निर्मानुष्यमृगे वने अनया मृगशाबाक्ष्या किमर्थं सह तिष्ठसि। मयस्त्वथा ब्रवीद्राम पृच्छन्तं तं निशाचरं श्रूयतां सर्वमाख्यास्ये यथा वृत्तमिदं मम। हेमानामाप्सरा ताता श्रुतपूर्वा यदि त्वया दैवतैर्मम सा दत्ता पौलोमीव शतक्रतोः। तस्यां सक्तमनास्तात 5 वर्षशतान्यहं सा च दैवतकार्येण 13 समागताः। वर्षं 14 चैव ततो हेममयं पुरं वज्रवैडूर्यचित्रं च मायया निर्मितं मया। तत्राहमवसं दीनः तया हीनः सुदुःखितः तस्मात् पुरा दुहितरं गृहीत्वा वनमागतः। इयं ममात्मजा राजन् तस्याः कुक्षौ विवर्धिता। भर्तारमनया सार्धम् अस्याः प्राप्तोऽस्मि मार्गितुं कन्यापितृत्वं दुःखं हि सर्वेषां मानकाङ्क्षिणाम्। कन्या हि 2 कुले नित्यं संशये स्थाप्य तिष्ठति पुत्रद्वयं ममाप्यस्यां भार्यायां सम्बभूवः। मायावी प्रथमस्ताता दुन्दुभिः तदनन्तरं एवं ते सर्वमाख्यातं यथा तत्त्वेन पृच्छतः। त्वामिदानीं कथं ताता जानीयां को भवानिति एवमुक्तस्तु तद्रक्षः विनीतम् इदमब्रवीत्। अहं पौलस्त्यतनयः दशग्रीवश्च नामतः मुनेर्विश्रवसो यस्तु तृतीयो ब्रह्मणो भवतु। एवमुक्तस्तदा राम राक्षसेन्द्रेण दानवः महर्षेस्तनयं ज्ञात्वा मयो हर्षमुपागतः। दातुं दुहितरं तस्मै रोचयामास यत्र वै करेण तु करं तस्याः ग्राहयित्वा मयस्तदा प्रहसन् प्राह दैत्येन्द्रः राक्षसेन्द्रमिदं वचः।
इयं ममात्मजा राजन् हे मयाप्सरसाद्धृता कन्या मन्दोदरी नाम पत्न्यर्थं प्रतिगृह्यताम् बाढमित्येव तं राम दशग्रीवोऽभ्यभाषत प्रज्वाल्य तत्र चैवाग्निम् अकरोत्पाणिसंग्रहम् सहितस्य मयो राम शापाभिघ्नस्तपोधनात् विदित्वा तेन सा दत्ता तस्य पैतामहं कुलम् अमोघां तस्य शक्तिं च प्रददौ परमाद्भुतां परेण तपसा लब्धां जघ्निवान् लक्ष्मणं यया एवं स्वीकृतदारो वै लङ्काया ईश्वरः प्रभुः गत्वा तु नगरीं भार्ये भ्रातृभ्यां समुपाहरत् वैरोचनस्य दौहित्रीं वज्रज्वालेति नामतः तां भार्यां कुम्भकर्णस्य रावणः समकल्पयत् गन्धर्वराजस्य सुतां शैलूषस्य महात्मनः सरमां नाम धर्मज्ञां लेभे भार्यां विभीषणः तीरे तु सरसो वै तु संजज्ञे मानसस्य हि सरस्तदा मानसं तु ववृधे जलदागमे मात्रा तु तस्याः कन्यायाः स्नेहेनाक्रन्दितं वचः सरो मा वर्धयस्वेति ततः सा सरमाभवत् एवं ते कृतदारा वै रेमिरे तत्र राक्षसाः स्वां स्वां भार्याम् उपागम्य गन्धर्वा इव नन्दने ततो मन्दोदरी पुत्रं मेघनादम् अजीजनत् स एष इन्द्रजिन्नाम युष्माभिः अभिधीयते जातमात्रेण हि पुरा तेन रावणसूनुना रुदता सुमहान्मुक्तः नादो जलधरोपमः जडीकृता च सा लङ्का तस्य नादेन राघव पिता तस्याकरोन्नाम मेघनाद इति स्वयम् सोवर्धत तदा राम रावणान्तःपुरे शुभे रक्ष्यमाणो वरस्त्रीभिः छन्नः काष्ठैरिवानलः मातापित्रोर्महाहर्षं जनयन् रावणात्मजः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 12 सर्गः।